नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। करपत्रस्य आरम्भात् प्राक् किञ्चित् अत्र पश्यामः। अत्र सामान्यतया लोके जनाः लौकिक इच्छायाम् एव अथवा इच्छासु व्यस्ताः सन्ति। यदा यदा परमात्मानं प्रति चिन्तयन्ति तदानीं तत्र सर्वदा मनसि लौकिक इच्छा, लौकिकविषये एव चिन्तनं भवति। लौकिकविषयेषु किमपि इच्छा भवति तस्य विषये एव प्रार्थना भवति। मह्यम् एतत् ददातु, मम कृते एतत् ददातु, अत्र मम पुत्रस्य किमपि भवतु, पुत्रस्य विवाहः भवतु, धनं भवतु अथवा अन्यत् किमपि एवं भवति। परन्तु एतादृश लौकिक इच्छा यदा लौकिक इच्छायाः विषये यदा प्रार्थना भवति तदानीं तत्र किम् अवगन्तव्यम् इति चेत् तत्र लौकिकविषयाः तत्र क्षणिकाः सन्ति। तेन निरन्तरसुखं कदापि न लभ्यते, निरन्तर आनन्दं कदापि न लभ्यते। तर्हि यदा तत्र लौकिकविषयेषु प्रार्थना भवति तदानीं परमात्मा तु तस्य विषये अनुग्रहम् अपि करोति। तर्हि तदानीं तेन आध्यात्मिकलाभः न लभ्यते। लौकिकविषयेषु प्रार्थना भवति चेत् तदानीम् आध्यात्मिकविषयेषु लाभः न भवति। तर्हि यदा तत्र परमात्मानं प्रति अस्माकं सम्भाषणं यदा भवति तदानीं किं प्रष्टव्यम् इति चेत् लौकिकविषयेषु प्रार्थना न भवेत्। लौकिकविषयेषु लौकिक इच्छायाः पूर्त्यर्थं प्रार्थना न भवेत्। परन्तु किं प्रष्टव्यं परमात्मानम् इति चेत् भक्तिः इति बहु महान् विषयः अस्ति। यदा परमात्मानं प्रति अस्माकं सम्भाषणं भवति तदानीं सर्वदा भक्तिः एव प्रष्टव्या, न तु लौकिकविषयाः। लौकिक विषयेषु यदि लाभः लभ्यते चेदपि तदानीं विषयेन निरन्तरसुखं, निरन्तर आनन्दं न लभ्यते। तत्तु केवलं क्षणिकमेव। तदर्थम् अत्र एका कथा वर्तते। तत्र याज्ञवल्क्यः इति कश्चन ऋषिः आसीत्। तर्हि एकदा तस्य स्वास्थ्यं सम्यक् नासीत्। तस्य तु पत्नीद्वयम् आसीत्, मैत्रेयी अपि च कात्यायनी इति। तर्हि तस्य स्वास्थ्यं सम्यक् नासीत् इति कृत्वा तस्य पत्नीद्वयमपि तस्य पालनं सम्यक्तया कृतवत्यौ। तर्हि किञ्चित् कालानन्तरं तस्य स्वास्थ्यमपि सम्यक् जातम्। अस्मिन् जगति केचन जनाः सामान्याः, केचन जनाः विशिष्टाः। एवमेव मनुष्याः इत्युक्ते पुरुषाः भवतु महिलाः भवतु, केचन सामान्याः, केचन विशिष्टाः। तर्हि यदा तत्र यज्ञवाल्क्यः ऋषिः तस्य स्वास्थ्यं सम्यक् जातं तदानीं तेन तत्र कात्यायनी इति या पत्नी आसीत् तां प्रति तेन ऋषिणा उक्तं, भवती मम कृते बहु किमपि कृतवती, मम स्वास्थ्यलाभार्थम् अहं बहु प्रसन्नः अस्मि, भवत्याः कृते किमपि दातुम् इच्छामि, भवती किम् इच्छति इति सः पृच्छति।
तदानीं सा पत्नी वदति, कात्यायनी इति या पत्नी आसीत् सा तु सामान्या आसीत्। सा पृच्छति, मम कृते नूतनवस्त्राणि आवश्यकानि, मम कृते आभरणानि आवश्यकानि, मम कृते एतद् आवश्यकं तदवश्यकम् इति तस्य कृते बहु किमपि आवश्यकम् आसीत् इति कृत्वा सा सर्वं वदति, एतत् ददातु तद् ददातु इति। तर्हि ऋषिः तेन किं कृतं, ऋषिना किं कृतम् इति चेत् तेन यत्किमपि पृष्टमासीत् तत् सर्वं सः ददाति। तर्हि इदानीं कात्यायनी सा सन्तुष्टा जाता। तर्हि इदानीं तदनन्तरं सः गच्छति मैत्रेयीं प्रति। सः पृच्छति, भवती किम् इच्छति? भवती अपि मम कृते बहु किमपि कृतवती। यदा मम स्वास्थ्यं सम्यक् नासीत् अहं बहु प्रसन्नः अस्मि, भवती किम् इच्छति? अहं किमपि दातुम् इच्छामि इति सः पृच्छति। भवती किम् इच्छति? भवती वस्त्राणि इच्छति वा, आभरणानि इच्छति वा, अन्यत् किमपि इच्छति वा, धनम् इच्छति वा, किम् इच्छति इति। तदानीं मैत्रेयी किमपि न उक्तवती, सा तूष्णीम् एव अभवत्। तदानीं ऋषिः पुनः पृच्छति, किञ्चित् कालात् पूर्वं मया तु कात्यायनीं प्रति एतादृशः प्रश्नः पृष्टः। तदानीं सा उक्तवती, मम कृते नूतनवस्त्राणि, नूतन आभरणानि इति एवं रीत्या बहु किमपि आवश्यकम् इति सा उक्तवती। तदर्थं मया सर्वं तस्य कृते मया सर्वं दत्तम् आसीत् इति सः उक्तवान्। इदानीं भवती किम् इच्छति? वदतु, कृपया वदतु, भवती किम् इच्छति इति। तदानीं मैत्रेयी सा उक्तवती, यत्किमपि भवान् उक्तवान्, वस्त्राणि, आभरणानि, एतानि सर्वाणि तु मम पार्श्वे सर्वदा न भवन्ति। तर्हि एतैः मम अमृतत्वं न जायते। एतादृश वस्त्रैः अहं किं करोमि? मम तु लाभः नास्ति। अद्य अस्ति, श्वः न भवति, तेन मम लाभः न भवति। तर्हि किमर्थं मया एतत् सर्वं स्वीकर्तव्यम् इति सा पृष्टवती। एतानि वस्त्राणि अद्य सन्ति, श्वः तस्य नाशः भवति, श्वः पुनः एवं नूतनरूपेण एव न भवति खलु। नूतनवस्त्रम् इदानीम् अस्ति, परन्तु श्वः तथा न भवति। तर्हि एतादृशवस्त्रैः मम लाभः कः इति कृत्वा वस्त्राणि मास्तु इति सा उक्तवती। एवमेव आभरणानि, यानि आभरणानि सन्ति अद्य सम्यक् अस्ति, अद्य सम्यक् सन्ति इति भाति, परन्तु तस्यापि परिवर्तनं जायते। इदानीं पुरातन आभरणानि यानि सन्ति तानि ग्रहीतुम् अहं न इच्छामि, यतोहि पुरातनानि सन्ति। तर्हि अद्य यद् नूतनम् अस्ति तत्तु श्वः पुनः पुरातनं जायते, अतः तेषां परिवर्तनं सर्वदा जायते। अपि च एतानि आभरणानि सर्वदा निरन्तररूपेण तिष्ठन्ति इत्यपि नास्ति इति कृत्वा एतदपि आभरणानि अपि न आवश्यकं मम कृते। भवान् तु बहु उत्तमः अस्ति, मम कृते एतत् सर्वं दातुम् इच्छति, परन्तु एतानि तु निरन्तररूपेण न तिष्ठन्ति इति कृत्वा एतानि मास्तु इति सा उक्तवती। तर्हि यदा अहम् अस्मात् जगतः यदा अहं गच्छामि, यदा मम मरणं जायते, तदानीम् एतानि सर्वाणि तु मम पार्श्वे न भवन्ति। तदानीं तु अस्मात् संसारात् अहं किमपि गृहीत्वा न गन्तुं शक्नोमि। तर्हि एतत् सर्वं त्यक्त्वा एव मया गन्तव्यं। तर्हि एतत् सर्वं मम कृते मास्तु इति सा उक्तवती। तर्हि इदानीं ऋषिः अवगतवान् यद् मैत्रेयी सा भिन्ना, कात्यायनी तु भिन्ना। कात्यायनी सामान्या आसीत्, मैत्रेयी तु सामान्या नासीत्। तर्हि सा पृच्छति, मैत्रेयी पृच्छति, किमर्थं भवान् एतत् सर्वं मम कृते इति वदति? मम कृते एतत् सर्वं अनावश्यकं। तर्हि तत्र याज्ञवल्क्यः सः पृच्छति, कृपया वदतु, किम् इच्छति भवती इति।
तदानीं सा वदति तादृशवस्तु मम कृते ददातु यद् मम पार्श्वे सर्वदा भवति, यद् सर्वदा भवति, यदा अहं मम मरणं जायते तदापि मम पार्श्वे भवति, येन मम कृते अमृतत्वं लभ्यते, तादृशवस्तु एव आवश्यकं मम कृते, अन्यत् किमपि मास्तु। तर्हि एतत् श्रुत्वा याज्ञवल्क्यः बहु सन्तुष्टः। सः तस्याः कृते तत्र गूढरहस्यरूपेण ब्रह्मविद्यां ददाति। तर्हि तत्र किं किं कर्तव्यं, राजयोगे किं किं कर्तव्यम् इति सर्वं विस्तृतरूपेण वदति। मैत्रेयी अपि सन्तुष्टा जाता। तर्हि इदानीं तत्र इत्युक्ते मैत्रेयी सा सम्यक्तया ज्ञातवती तस्य कृते किम् आवश्यकम् इति सा ज्ञातवती इति कृत्वा स्पष्टतया सा पृष्टवती, मम कृते तादृशवस्तु ददातु येन मम अमृतत्वं लभ्यते इति सा पृष्टवती। परन्तु सामान्यजनाः तु न जानन्ति किम् आवश्यकं किं न आवश्यकम् इति न जानन्ति। सामान्यजनाः न जानन्ति। ते तु अनुचितरूपेण लौकिकविषयेषु पृच्छन्ति, एतद् ददातु तद् ददातु इति पृच्छन्ति। यथा कात्यायनी आसीत्, सा तु लौकिक विषयेषु वरं पृष्टवती। सामान्यतया जनाः एवमेव भवन्ति, तत्र लौकिक इच्छाः एव भवन्ति। यथा तादृशपुरुषेण सह मम विवाहः भवतु, तादृशमहिळया सह मम विवाहः भवतु, अथवा मम धनं भवतु, अथवा मम यशः भवतु, कीर्तिः भवतु इति एवं रीत्या जनाः पृच्छन्ति। तर्हि परन्तु एतादृशविषयाः तु निरन्तररूपेण न तिष्ठन्ति। अद्य एतानि सन्ति परन्तु श्वः न भवन्ति। तर्हि यथा एकः शिशुः अस्ति, सः तु यदा अग्निं पश्यति तदानीम् अग्निं स्पर्ष्टुम् इच्छति। शिशुः न जानाति यदा अग्नेः स्पर्शनं भवति तदा मम हस्तस्य जलनं भवति, मम हस्तः नष्टः भवति इति सः शिशुः न जानाति। इति कृत्वा सः पृच्छति, अहम् अग्नेः स्पर्शनं कर्तुम् इच्छामि इति। यदि स्पर्शनं करोति तर्हि तत्र दुःखमेव लभ्यते। एवम् अत्रापि एतादृशलौकिकविषयेषु इच्छा यदा भवति तदानीं दुःखमेव भवति, यतोहि एतादृशविषयाणां नाशः तु भवति। एतादृशविषयाः क्षणिकाः, अतः सर्वदा न निरन्तररूपेण न भवन्ति, अतः तेषां नाशः तु सर्वदा भवति। यदा नाशः भवति तदानीं तु तत्र दुःखम् एव जायते। तर्हि अत्र आध्यात्मिक स्तरे अस्माकम् आध्यात्मिकस्तरं प्रति गन्तव्यं चेत् तत्र किं प्रष्टव्यं, परमात्मनं प्रति अस्माकं कः सन्देशः भवेत् इति चेत् अस्माभिः भक्तिः प्राप्तव्या। तर्हि अस्माकं सम्भाषणे तत्र भक्तिः एव प्रष्टव्या। तर्हि मोक्षमार्गस्य चयनम् अस्माभिः कर्तव्यं। तेन एव निरन्तरसुखं लभ्यते, तेन एव मुक्तिः लभ्यते। तदेव मैत्रेयी इत्यस्याः कथायाम् आसीत्। साधकरूपेण वयं किं पृच्छामः परमात्मानम् इति चेत् भक्तिं विना अन्यत् किमपि न आवश्यकं। परमात्मा तु सर्वं जानाति, परमात्मा सर्वज्ञः अस्ति, सः तु सर्वं जानाति। अस्माकं किम् आवश्यकम् इति सः जानाति, यतोहि सः तु प्रत्येकं जीवेन सह तस्य सम्बन्धः अस्ति। प्रत्येकं जीवेन तस्य साक्षात् यः सम्बन्धः स एव ओतयोगः इति वयं वदामः, साक्षात् सम्बन्धः। अपि च सम्पूर्णजगता सह तस्य सम्बन्धः अपि अस्ति।
अस्माकं सम्बन्धः साक्षात् अस्ति परमात्मना सह, अपि च तदेव तत्र ओतयोगः। अस्माकं सम्बन्धः सम्पूर्णजगता सह वर्तते, अन्येन सह अन्येन द्वारा अपि अस्माकं सम्बन्धः अस्ति परमात्मना सह। तादृशसम्बन्धः एव प्रोतयोगः इति वयं वदामः। स तु सर्वत्र, स तु अन्तः अस्ति, बहिः अस्ति, सर्वत्र अस्ति। तर्हि सर्वत्र अस्ति, तर्हि सः सर्वं जानाति, अस्माकं किं किम् आवश्यकम् इति सः सर्वं जानाति। अतः किमर्थं प्रष्टव्यम्, एतद् ददातु तद् ददातु इति किमर्थं प्रष्टव्यं? यदा अस्माकं कृते आवश्यकं सः स्वयं ददाति, किमर्थं प्रष्टव्यं? यतोहि सः जानाति सर्वं। तर्हि सः अस्माकं विषये बहु अधिकं चिन्तनं करोति, यद् वयं स्वयं न कुर्मः। अस्माकं विषये वयं तावत् चिन्तनं न कुर्मः यावत् चिन्तनं परमात्मा अस्माकं विषये करोति। यतोहि प्रत्येकं क्षणं स चिन्तयति अस्माकं कृते किम् अपेक्षितं, किम् एतादृशमनुष्यः किं कर्तव्यं, किं करोति, अग्रे अनन्तरं किं करोति इति एतत् सर्वं सः जानाति। अतः यतोहि सः सर्वज्ञः अस्ति, सर्वत्र अस्ति, सर्वव्यापी अस्ति, सर्वं जानाति, सः अस्माकं मानसिकचिन्तनं कथमस्ति इति सः जानाति। अतः किमपि वक्तव्यं परमात्मानं प्रति चेत् तर्हि किं वक्तव्यं? सनो बुद्ध्या शुभया संयुनक्तु इति एव वक्तव्यम्। इत्युक्ते अस्माकं या बुद्धिः अस्ति तस्य बुद्धेः परमात्मनि विलीना भवतु, अस्माकं बुद्धिः परमात्मनि विलीना भवतु इति एव अस्माभिः प्रष्टव्यं। तदेव तत्र भक्तिः इति वयं वदामः। तदानीमेव सृष्टिचक्रे वयं 10वादनात् 12वादनपर्यन्तं गन्तुं शक्नुमः। यावत्पर्यन्तं तस्य विषये चिन्तनं नास्ति, केवलं लौकिकविषयेषु चिन्तनमस्ति, तदानीं वयं तु केवलं मनुष्याः, अन्तः पशवः, बहिः मनुष्याः, मनुष्यरूपेण पशवः वयं। यदा वयं तस्य विषये तस्य चिन्तनं यदा वयम् आरभामहे तदानीं वयं किं भवामः इति चेत् वयम् अन्तः अपि मनुष्याः, बहिः अपि मनुष्याः वयं भवामः। तर्हि तस्मिन् एव वयं विलीनाः भवामः यदा, तदानीं वयं अन्तः देवाः भवामः, बहिः मनुष्याः भवामः। तर्हि अत्र इत्युक्ते सारांशः कः इति चेत् अस्माभिः किं प्रष्टव्यम् इति चेत् अस्माभिः तत्र भक्तिः, मम कृते मह्यं भक्तिः ददातु, मम कृते भक्तिः ददातु इति एव अस्माभिः प्रष्टव्यम्। तर्हि अत्र इत्युक्ते भक्तिः पञ्चविधा भक्तिः अस्ति इति वयं जानीमः। तामसिकी भक्तिः, राजसिकी भक्तिः, सात्विकी भक्तिः, रागानुगा भक्तिः, रागात्मिका भक्तिः इति। तामसिकी भक्तिः इति अपरा भक्तिः, वस्तुतः भक्तिः एव नास्ति। तामसिकी भक्तिः या भक्तिः अस्ति तस्यां वयं किं वदामः, तत्र परमपुरुषः अस्ति इति वयं अङ्गीकुर्मः। तर्हि वयं वदामः, हे परमपुरुषः, हे परमपुरुषः, मम यः शत्रुः अस्ति तस्य हननं करोतु इति एव अस्माकं प्रार्थना भवति तामसिकी भक्तौ। तर्हि तत्र वयं किं न वदामः इति चेत्, हे परमपुरुषः, अहं त्वाम् इच्छामि इति, तत्र तादृश इच्छा न भवति। अस्माकम् इच्छा अस्ति मम शत्रोः मरणं भवतु इति एव इच्छा अस्ति इति कृत्वा तादृशभक्तिः तत्र तामसिकी भक्तिः। राजसिकी भक्तिः इत्युक्ते, हे परमपुरुषः, तत्र मम कृते किमपि ददातु, मम कृते एतद् ददातु तद् ददातु, मम कृते धनं ददातु, मम कृते पुत्रः ददातु, मम कृते पुत्रं ददातु, अथवा यत्किमपि इच्छा भवति तस्य एव अस्माकं तदेव वयं पृच्छामः, मम कृते एतद् ददातु। वयं न वदामः, हे परमपुरुषः, अहं त्वाम् इच्छामि इति, तादृश इच्छा न भवति अस्माकम्। इति कृत्वा एतादृशभक्तिः राजसिकी भक्तिः अस्ति। सात्विकी भक्तौ किं भवति इति चेत्, इत्युक्ते कश्चन मनुष्यः अस्ति, तस्य किम् इति चेत्,
तस्य तस्य इत्युक्ते तस्य तस्य किम् इच्छा अस्ति इति चेत् तत्र मम स्वास्थ्यं सम्यक् नास्ति, मम जीर्णशक्तिः सम्यक् नास्ति इति कृत्वा सः पृच्छति, हे परमात्मा, अहम् अत्र अस्मिन् लोके जीवितुं न इच्छामि, मम कृते मुक्तिं ददातु इति सः पृच्छति। यतोहि तत्र लोके यदस्ति, लोके ये विषयाः सन्ति तत्र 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 तस्य अनुभवः न शक्यते, यतोहि तस्य स्वास्थ्यं सम्यक् नास्ति, जीर्णशक्तिः नास्ति, अग्रे गन्तुं, तत्र वृद्धः जातः, अग्रे गन्तुं न शक्नोति, चलितुं न शक्नोति इति तादृश अवस्थायां सः पृच्छति, हे परमपुरुषः, हे परमात्मा, मम कृते मुक्तिं ददातु इति पृच्छति। वस्तुतः सः न इच्छति यद् परमात्मा अहं त्वाम् इच्छामि इति तादृश इच्छा तु नास्ति, हे परमात्मा अहं त्वाम् इच्छामि इति इच्छा नास्ति इति कृत्वा अत्र त्रिविधभक्तिः यद् इदानीं तत्र चर्चिता, तामसिकी भक्तिः, राजसिकी भक्तिः, सात्विकी भक्तिः इति त्रिविधापि भक्तिः वस्तुतः भक्तिः नास्ति, यतोहि तत्र स्वार्थः अस्ति। तत्र कीदृशभक्तिः अस्माभिः प्रष्टव्या इति चेत् तत्र केवला भक्तिः तत्र केवला भक्तौ रागानुगा भक्तिः, रागात्मिका भक्तिः इति। रागानुगा भक्तौ किं वयं वदामः इति चेत् तत्र रागानुगभक्तिः अपि उच्चाभक्तिः एव। तत्र वयं किं वदामः इति चेत्, हे परमात्मा, अहं त्वाम् इच्छामि, किमर्थम् इति चेत् मम कृते आनन्दः लभ्यते, तत्र आनन्दः लभ्यते इति कृत्वा अहं त्वाम् इच्छामि। तर्हि तत्रापि किञ्चित् तत्र स्वार्थः, यद्यपि तत्र भक्तिः उत्तमा भक्तिः एव, परन्तु तत्र स्वार्थभावना किञ्चित् अस्ति, यतोहि अहं त्वाम् इच्छामि, परन्तु किमर्थम् इच्छामि इति चेत् मम कृते आनन्दः लभ्यते इति कृत्वा अहं त्वाम् इच्छामि इति रागानुगा भक्तिः। रागात्मिका भक्तौ तत्र साधकः किमपि न इच्छति, भक्तः किमपि न इच्छति, सः किं वदति इति चेत्, हे परमात्मा, अहं त्वाम् इच्छामि, अहं तव प्रीत्यर्थम् अहं प्रयत्नं करोमि, अहम् अन्यत् किमपि न इच्छामि, अहं केवलं तव प्रीत्यर्थम् अहं प्रयत्नं करोमि, अन्यत् किमपि न इच्छामि इति कृत्वा इयमेव तत्र रागात्मिका भक्तिः इति वयं वदामः। तर्हि अत्र पञ्चविधभक्तिः इति इदानीम् अस्माभिः दृष्टं। तर्हि अन्ततो गत्वा अत्र किं परमात्मानं प्रति किं प्रष्टव्यम् इति चेत् केवलं भक्तिः एव अस्माभिः प्रार्थनीया, भक्तिः, मम कृते भक्तिं ददातु इत्येव प्रार्थनीया, न तु अन्यत् किमपि, अन्यत् धनं वा भवतु, वस्त्रं वा भवतु, अथवा यत्किमपि लौकिकविषयः भवतु, तस्य कृते अस्माकम् इच्छा न भवेत् इत्येव अत्र सारांशः। अतः अत्र अस्मिन् जगति केचन जनाः सामान्याः, इत्युक्ते प्रायेण जनाः सामान्याः, ते किं पृच्छन्ति इति चेत् लौकिकविषयेषु एव तेषां प्रार्थना भवति, परन्तु केचन जनाः विशिष्टाः, ये तु भक्तिम् इच्छति, केवलाभक्तिम् इच्छन्ति केचन जनाः इति अत्र विषयः अस्ति। तर्हि इदानीं भगिनी, केवलभक्ति रागात्मिका भक्ति समाना अस्ति? रागानुगभक्ति, रागात्मिका भक्ति इत्युक्ते उभयत्र ते परमात्मानमेव इच्छन्ति। रागानुगभक्तौ अपि रागात्मिकभक्तौ अपि परमात्मानम् इच्छन्ति, परन्तु भेदः कः इति चेत् रागानुगभक्तौ सः भक्तः परमात्मानम् इच्छति। किमर्थम् इच्छति इति चेत् यतोहि तस्य कृते आनन्दः लभ्यते, परमात्मनः चिन्तनेन तस्य कृते आनन्दः लभ्यते इति कृत्वा सः इच्छति। परन्तु रागात्मिकभक्तौ सः किमपि न इच्छति, केवलं परमात्मनः तृप्त्यर्थं तस्य भक्ति वा केवला भक्ति समान पर्यायवाची भवति अर्थः? केवला भक्तौ विधद्वयम् अस्ति, रागानुगभक्तिः, रागात्मिका भक्तिः।
प्रभेदद्वयं भवत्याः ध्वनिः न श्रूयते भगिनि। केवला भक्ति प्रभेदद्वयं भवति। एक अस्ति रागात्मका, अन्यमस्ति रागात्मकादि भक्ति। न न द्विविधा भक्तिः अस्ति। केवला भक्तिः रागानुगा रागात्मिका। रागानुगा रागात्मिका इति भक्तिः। ओके, धन्यवादः। अस्तु भगिनि, धन्यवादः। तर्हि इदानीम् अस्माकं करपत्रं प्रति गच्छामः। तर्हि एकक्षणम् अहं स्क्रीन् शेर् करोमि। दृश्यते वा मम स्क्रीन्? इदानीम् अस्ति। स्क्रीन् दृश्यते चेत् अत्र किं कुर्मः सरला भगिनी? अत्र अन्य कश्चित् ओके भगिनी, इत्युक्ते अत्र मम स्क्रीन् दृश्यते चेत् अत्र किं कुर्मः इति चेत् अस्मिन् जगति मनुष्याः कथं जीवेयुः? दृश्यते इदानीम्? ओके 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 अस्मिन् जगति मनुष्याः कथं जीवेयुः इत्यस्मिन् पुनः एकवारं किं कुर्मः इति चेत् झटिति एकवारं पठित्वा अग्रे गच्छामः। सम्पूर्णतया वक्तव्यम् इति नास्ति, किमपि वक्तव्यम् इति नास्ति। एकवारं भवती पठतु, तदनन्तरं एकवारं पठतु, तदनन्तरं अधिकं यत्र पूर्वं किञ्चित् पूर्वमेव पठितमासीत् खलु, अतः पुनस्मरणत्वेन किञ्चित् एकवारं पठित्वा अग्रे गच्छामः। ओके, मनुष्याणां पूर्णतया प्रतिबिम्बितं चैतन्यं वर्तते इति कारणेन एव मनुष्याः स्वतन्त्रक्रियायां शुभाशुभयोः भेदं च अपि कर्तुं समर्थाः भवन्ति। शुभम् अशुभं च सापेक्षिकः विचारः अस्ति। किं शुभं किं च अशुभम् इति अस्माभिः निर्धातव्यम् इति वयं जानीमः। सगुणब्रह्मवत् प्रत्येकं जीवात्मा मुक्तः स्यात् इति उद्देशेन सगुणब्रह्मणा सृष्टि आनीता। एतेन एव अभिप्रायेण स्थूलात् सूक्ष्मपर्यन्तं विकासस्य गतेः अन्तिम अवस्थायां कतिपयानाम् एकानां प्रतिनिधित्वं कुर्वन्तः मानवाः पूर्णतया प्रतिबिम्बितेन जीवात्मना सह प्रकटीभवन्ति। सूक्ष्मं प्रति प्रगति भगिनी इति स्क्रीन् क्षम्यतां भगिनि, अत्र किमपि जातम्। मानवः पूर्णतया प्रतिबिम्बितेन जीवात्मना सह प्रकृति भवन्ति। सूक्ष्मं प्रति प्रगति यदा भवति तदा जीवात्मनि प्रकृतेः प्रभावः न्यूनः भवति। यतो हि वयं पश्यामः यत् पशूनाम् अपेक्षा मनुष्याणां जीवात्मनि प्रकृतेः प्रभावः न्यूनं भवति। सगुणब्रह्मण दयायाः कारणेन एव जीवात्मनि प्रकृतेः प्रभावः न्यूनम् अस्ति इति स्पष्टम्। प्रकृतिः सगुणब्रह्मण च सृष्टेः आरम्भे एव सन्धिं कृतवन्तौ स्यातां, यतो हि तदा एव एतत् सम्भवति। अन्यथा प्रकृतिः यस्याः स्वभावः एव यथाशक्ति पुरुषस्य गुणान्वयकरणम्। पुरुषः स्वप्रभावात् न मुञ्चति स्म, यद्यपि सृष्टि अवस्थायां यत्र स्थूलात् सूक्ष्मं प्रति गतिः भवति तत्र प्रकृति स्वेच्छया स्वबन्धनात् चैतन्यं पुरुषं मुञ्चति इति दृश्यते।
तथापि जीवात्मा बन्धने एव तिष्ठति, यतः सृष्टे स्थूलात् सूक्ष्मं प्रति गतिः न समाप्ता भवति। यदि अस्यां वशीकृतायाम् अवस्थायां काचित् चेतनसत्ता स्वतन्त्रतया कार्यं करोति तर्हि प्रकृत्या स्वभावः तस्य दण्डनम् एव। अस्य दण्डस्य फलस्वरूपत्वेन जीवात्मनः सूक्ष्मतां प्रति अग्रे विकासात्मिका गतिः अस्थायीरूपेण प्रभाविता भवति। तो अत्रापि इति दत्तमस्ति मनुष्य पशुभ्य इति योनि आगच्छति तो तस्य प्रगति भवति। यदि प्रगति भवति चेतन स्पष्टी भवति प्रतिबिम्ब चेतनस्य मनुष्य मनसि। तो तत्र यदि प्रतिबिम्ब स्पष्टमस्ति इदानीं कोऽपि मनुष्येन सूक्ष्मं प्रति तस्य प्रगति भवेत् इत्यस्य कारणे सगुणब्रह्मस्य कृपा इत्यस्य आवश्यकता अस्ति। तस्य सेवा विना न भवति। अपि मनुष्य ये कर्मणा सः आगच्छति तत् फलानि तस्य तेन भोक्तव्यं भवति। गति कथा भवेत् इति इत्यस्य दण्डरूपेण इति भवति। कर्मफलस्य दण्डरूपेण आगच्छति गति तस्य प्रगति सूक्ष्मप्रति इति अस्ति। साधु। आम् आम् इत्युक्ते अत्र किमस्ति इति चेत् मनुष्यः सृष्टिचक्रे तस्य गतिः अस्ति। तत्र षड्वादनात् द्वादशवादनपर्यन्तं तत्र यदा जीवाः आविर्भूताः प्रकृतेः प्रभावात् तर्हि दशवादने मनुष्याणाम् आविर्भावः अस्ति। यद्यपि मनुष्येषु सत्त्वगुणस्य प्राधान्यम् अस्ति परन्तु तथापि इतोपि ते बन्धने एव सन्ति। अत्र प्रतिसञ्चरधारायां सत्त्वगुणस्य प्राधान्यम् अस्ति। तथापि दशवादने मनुष्येषु प्रकृतेः प्रभावः इदानीमपि अस्ति। तर्हि यावत्पर्यन्तं सत्त्वगुणः यावत्पर्यन्तं गुणः अस्ति तावत्पर्यन्तं ते बन्धने एव भवन्ति। अतः इत्युक्ते सम्पूर्णतया ते मुक्ताः न सन्ति। अतः यदा ते स्वतन्त्रतया कार्यं कर्तुम् इच्छन्ति तदानीं तत्र प्रकृतेः नियमस्य विरोधः भवति चेत् तर्हि दण्डनमेव अवश्यं भवति। प्रकृतिः तु दण्डयति एव। तर्हि कर्मफलरूपेण तेषां दण्डनं तु भवति एव। तर्हि यदा दण्डनं भवति तदानीम् अग्रगतिः न भवति। तर्हि अधोगतिः भवति। तदानीं तेषां मार्गः तु मुक्तिमार्गे तेषां गमनं न भवति। तर्हि विपरीतगति अधोगतिः एव तेषां भवति खलु। अतः इति अत्र स्मर्तव्यम्। ओके अग्रे भगिनि। सृष्टौ यत्र चैतन्यस्य प्रतिबिम्बं स्पष्टतरं भवति तत्र प्रकृतिप्रभावः न्यूनः अस्ति इति अवलोकितम्। यदि जीवात्मा चैतन्यस्य प्रतिबिम्बं विस्तारयितुं विकासयितुं न च शक्नोति तर्हि सूक्ष्मतां प्रति स्वस्य वेगं वर्धयति। यतः जीवात्मनि प्रकृतेः प्रभावः न्यूनी भवति तदा जीवात्मा शीघ्रं पूर्णसूक्ष्मतां प्राप्तुं शक्यते स्म। अतः सत्कर्माणि तानि सन्ति यानि चैतन्य प्रतिबिम्बं विस्तारयन्ति प्रकृतिनियमस्य विरुद्धगमनं विना। प्रकृतेः नियमान् अनुसरणं तथा च तस्याः आज्ञानुसारं कार्यकरणं कर्मणां कर्मफलानां परिणामस्वरूपं दुःखं निवारयति। यदि चेतनायाः प्रतिबिम्बस्य घनत्वस्य वर्धनेन प्रकृतेः धारणं न्यूनी भवति अनेन अतीव शीघ्रं कश्चन परमपदं गन्तुं शक्नोति। यानि कर्माणि कञ्चित् प्रकृतिनियमानाम् अनुसरणं कारयन्ति तथा च चैतन्यप्रतिबिम्बस्य घनत्वं वर्धयन्ति तानि उत्तमकर्माणि आदर्शकर्माणि इति उच्यन्ते। एतानि कर्माणि विद्यामाया इति अपि उच्यते। तो यथा भवती उक्तवती इतोपि एकं वाक्यम् अस्ति भगिनि। एतानि विद्यामाया वैराग्य विवेकयोः सह सम्बन्धः अस्ति।
तो विद्यामाया किम् अस्ति? विद्यामाया यत् 10वादनतः 12वादनं पर्यन्तं मुक्ति प्रतिं यदि साधना भवति, प्रगति भवति, तत्र यत् कर्माणि कुर्मः आदर्शकर्माणि तत् विद्यामाया भवति। किन्तु विद्यामाया कथं करणीयं तस्य कृते विवेकवैराग्य तस्य प्रयोगः भवेत् इति विवेकवैराग्य विना विद्यामाया या कर्माणि भवन्ति ते आदर्शकर्माणि न भवितुं शक्नोति। तो इति शुद्ध विशुद्ध मन न भवति विवेकवैराग्य विना। तो इति अस्ति। तो यदि विशुद्ध विद्यामाया अनेन चित्तं शुद्धं भवति, चित्तं शुद्धं भवति, तत् प्रतिबिम्बमपि स्पष्टीरूपेण प्रकटीभवति। तो इति अस्ति तस्य प्रतिबिम्बघनत्व वर्धनं भवति घनत्वस्य इति अस्ति दत्तं। यदि इति न भवति तस्य विपरीतं भवति। कर्माणि यदि आदर्शकर्माणि नास्ति, परमात्मनः प्रति इच्छा नास्ति, कर्माणि विषयान् प्रति भवति, तत्र अधोगति भवति तदा। आमां समीचीनं भगिनि। अत्र इतोपि एकं वक्तव्यं यत् अत्र विषयद्वयम् आवश्यकमस्ति। अग्रगति 10वादनात् 12वादनपर्यन्तं गन्तव्यं चेत् अत्र विषयद्वयम् आवश्यकम्। एकः तु अस्माकं प्रतिबिम्बस्य विस्तारः, तत्र चैतन्यस्य यः प्रतिबिम्बः अस्ति तस्य इतोपि स्पष्टतया विस्तारः आवश्यकः अस्ति एकं। द्वितीयं तु प्रकृतेः नियमानां पालनम् इति विषयद्वयं खलु, विषयद्वयम् आवश्यकं। चैतन्यप्रतिबिम्बस्य विस्तारः प्रकृतिनियमस्य विरुद्धगमनं विना इति विषय। प्रकृतिः तत्र प्रकृतिः किम् इच्छति? 10वादने प्रकृतिः किम् इच्छति? प्रकृतिः इच्छति यद् अस्माकं गमनम् अग्रे भवेत् इति एव इच्छति खलु। तर्हि तदनुगुणम् अस्माकं व्यवहारः नास्ति चेत् तर्हि प्रकृतिविरुद्धः अस्ति। इत्युक्ते अग्रे गमनार्थं किम् अपेक्षितम् इत्युक्ते सात्विक आहारः अपेक्षितः अस्ति अग्रे गमनार्थम्। अस्माकं मनः सात्विकम् अस्ति चेदेव अग्रे गन्तुं शक्नुमः। तर्हि तदनुगुणम् अस्माकम् आहारः नास्ति, विरुद्ध आहारं स्वीकुर्मः, तदानीं प्रकृतेः नियमानां पालनं नास्ति, प्रकृतेः विरोधः अस्ति। प्रकृतेः विरोधः अस्ति चेत् तत्र प्रयत्नमपि नास्ति। तत्र चैतन्यस्य विस्तारार्थं प्रयत्नं, चैतन्यस्य यः प्रतिबिम्बः अस्ति तस्य विस्तारार्थमपि प्रयत्नः नास्ति इति कृत्वा अग्रगतिः न भवति खलु। तदर्थमेव विवेकः वैराग्यम् अपेक्षितं। विवेकः अस्ति चेत् वयं निर्धारयितुं शक्नुमः, ओ मया सात्विक आहारः एव स्वीकर्तव्यः, तामसिक आहारः न स्वीकर्तव्यः, यतोहि तत्र तामसिकाहारस्य ग्रहणेन मम अधोगतिः भवति, अग्रगतिः न भवति। प्रकृतिः इच्छति, तत्र सृष्टिचक्रे स्पष्टतया प्रकृतिः पुरुषः द्वौ अपि किम् इच्छतः इति चेत् अस्माकम् अग्रगतिः भवति इति एव तेषामपि इच्छा अस्ति। अग्रगतिः भवतु, तेन अस्माकमपि मुक्तिमोक्षः भवतु इति एव तयोः अपि इच्छा वर्तते। परन्तु तदनुगुणम् अस्माकं व्यवहारः नास्ति। वयम् अग्रगति प्राप्तुं वयं प्रयासं न कुर्मः तर्हि अस्माकं व्यवहारः अधोगतिं प्राप्तुम् अस्माकं व्यवहारः अस्ति चेत् अधोगतिः भवति। तत्तु प्रकृतेः नियमस्य विरोधः अस्ति खलु। इत्युक्ते प्रकृतिः इच्छति यद् अस्माकं व्यवहारे रात्रौ अस्माकं निद्रा भवतु इति अस्माकं प्रकृतेः नियमः अस्ति। तत्र यावती निद्रा अपेक्षिता तावती निद्रा अस्माभिः स्वीकर्तव्या। परन्तु वयं रात्रौ अपि बहिः गच्छामः, चलचित्रं पश्यामः अथवा अन्यत् किमपि कुर्मः निद्रां त्यक्त्वा, तत्तु प्रकृतेः नियमस्य विरोधः अस्ति खलु। तर्हि इति एवं रीत्या यदा वयम् अस्माकं व्यवहारः प्रकृतेः नियमस्य विरोधे अस्ति, अपि च साधनामपि वयं न कुर्मः अस्माकं चैतन्यस्य प्रतिबिम्बस्य विस्तारार्थं, तर्हि तत्र सम्पूर्णतया विरोधगमनम् अस्ति। अतः सृष्टिचक्रे अग्रगतिः न भवति, मुक्तिमोक्षः तु न भवति एव।
तर्हि तत्र कीदृशकर्माणि अपेक्षितानि तदर्थम् इति चेत् अत्र उत्तमकर्माणि विद्यामायायाः सहायम् अपेक्षितम्। अग्रगतिं प्राप्तुं विद्यामायायाः सहायम् अपेक्षितं। मायायां प्रकृतिः सर्वदा इत्युक्ते दुष्टा इति नास्ति। यद्यपि प्रकृतेः बन्धनम् अस्ति, प्रकृतिः सर्वदा दुष्टा इति नास्ति। प्रकृतेः सहायम् अस्माकम् अपेक्षितमस्ति अग्रगतिं प्राप्तुं। विद्यामायायाः सहायम् अपेक्षितमस्ति। तावत् द्वादशवादनात् पूर्वं किञ्चित् प्राप्तव्यं चेत् विद्यामायायाः सहायम् अपेक्षितम्। अविद्यामायायाः सहायेन तु अधोगतिः भवति, विद्यामायायाः सहायेन अग्रगतिः भवति। किञ्चित् पर्यन्तम् अग्रगतिः भवति, ततः अग्रे परमात्मनः सह ऐक्यं प्राप्तव्यं चेत् तदानीं गुणातीतस्थलम् अस्माभिः प्राप्तव्यम्। ओके, अस्तु, अग्रे भगिनि। अस्तु। वैराग्यं सामान्यतया संसारात् निवृत्ति अपि च अतितपः कृत्वा कठोरत्यागेन जीवनयापनम् इति अस्मिन् अर्थे अवगम्यते। वैराग्यम् इत्यस्य एवम् अर्थः नास्ति। वैराग्यं कञ्चित् एकान्तवासिनं न करोति। वैराग्यम् इत्युक्तौ केवलं वस्तूनाम् उचितोपयोगस्य ज्ञानम् अपि च तेषाम् उचितप्रयोगं कर्तुं प्रयत्नः अवश्यं मनसः स्थूलानां विषयाणां नियन्त्रणेन कार्यं विना इति अर्थः। यथा उदाहरणत्वेन मद्यम् एकं मादकद्रव्यं यत् शरीरमनसौ विषये हानिकारकम् अस्ति, अतः मद्यस्य मादकत्वेन प्रयोगः त्यक्तव्यः। यदा वैद्याः विविधरोगाणाम् औषधौ मद्यम् उपदिशन्ति तदा मादकं मद्यं रोगिणां दुःखनिवारणार्थम् औषधं भवति। एवं तदेव मद्यं स्वस्य प्रयोगभेदद्वारा हानिकारकमादकद्रव्यात् उपयोग औषधरूपेण स्वस्य चरित्रं परिवर्तयति। मद्यस्य औषधत्वेन प्रयोगः एव तस्य उचितः उपयोगः अस्ति। यः कोऽपि औषधरूपेण मद्यस्य प्रयोगं करोति स मद्यस्य प्रभूतप्रभावे आत्मानं न स्थापयति। वस्तुनः सम्यक् प्रयोग एव वैराग्यं। वैराग्यविचारान्तर्गते कस्यचित् वस्तुनः उचितप्रयोगेन कस्यचित् मनः सूक्ष्मं भवति। कस्यचित् मनः वस्तुनः निरन्तराकाङ्क्षाया दासः न भवति। कश्चन वस्तुनः विषये उदासीन भवति। उदासीनतायाः विकासेन अथवा निरन्तर स्थूलवस्तुभिः कश्चन अनाकृष्ट चेत् तस्य मनः सूक्ष्मं भवति। मनसः गति सूक्ष्मतां प्रति इति उक्तौ मनसः उपरि प्रकृतेः प्रभावस्य न्यूनता सा च मुक्तिं प्रति प्रगति। यथा मुक्ति तदा एव सम्भवति यदा कश्चन प्रकृतिप्रभावात् मुक्तः भवति। तो इदानीं वैराग्यस्य कृते दत्तमस्ति। वैराग्य इत्युक्ते एकान्त कुत्रापि यत्र एकान्ता अस्ति तत्र गन्तव्यं, संसारस्य त्यागं कृत्वा गन्तव्यं वा इति नास्ति। शरीरस्य बहु कष्टं दत्वा तिष्ठितम् इति वैराग्यस्य माना नास्ति। तस्य अर्थमिति अस्ति यत् वस्तूनि प्रति आकाङ्क्षा अस्ति, तस्य आकाङ्क्षा शनैः शनैः न्यूनीकृत्वा तस्य प्रति आसक्तिः न भवेत् इति वैराग्य अर्थमस्ति। विराग यथा भवती अस्माभिः उक्तवती, वैराग मीन्स् विराग विशिष्टे आसक्ति त्याग इति भवति विराग। विरागस्य भावः, विरागस्य भावः इति अस्ति वैराग्य इति। अनेन एव अस्माभिः स्थूलतया सूक्ष्मतया स्थूलतः सूक्ष्मपर्यन्तं
प्रगतिः भवति अनेन। सम्यक् भगिनि, सम्यक्। अस्तु, निरन्तरं यदि अस्माभिः प्रयासः करणीयं, न तु कदापि कर्तव्यं कदापि न कर्तव्यम् इति न भवति, इण्टर्मिटेण्ट् न भवेत्। इत्युक्ते वैराग्यम् इत्युक्ते जगतः त्यागः इति नास्ति। वैराग्यम् इत्युक्ते जगति एव वयं वासं कुर्मः, तथापि विषयेषु अस्माकम् आसक्तिः न भवति, विषयेषु रागः न भवति। अस्माकं मनः तु परमात्मनि भवति, परन्तु जगति वसामः। अत्र उदाहरणं दत्तमस्ति, यथा मदरा इति अल्कोहाल् इत्यस्य प्रयोगः भवति, तत्र औषधरूपेण यदि साधु अस्ति, किन्तु यदि वयं तत् मद्यस्य प्रभावेन आगच्छामः तत्र इति हानिकारकं भवति। सम्यक् सम्यक्। अस्तु, अग्रे भगिनि। अहम् एतत् भगिनि, अन्य कोऽपि पठितुम् इच्छति वा? कुमार महोदय अथवा स्वामीजी अथवा सुचित्रा भगिनी अस्ति, पठितुम् इच्छति? भगिनी, मम एक पेशेण्ट् आसीत्, सा इति बहु अल्कोहालिक्, तस्या कृते धनं नासीत्, अल्कोहाल् सा न क्रेतुं शक्नोति। cough syrup has 80% alcohol, so she's using that, my God. And she drank so much, and then she came in poisonous. I mean, she came under the influence of that. We had to really do her, desensitize her. वैराग्यस्य उचित उदाहरणम्। अस्तु भगिनि, सुचित्रा भगिनि। शुभाशुभयोः मध्ये विवेचनम् एव विवेकः। मद्यस्य मादं जनयितुं प्रयोगः इति आलोचना दोषाय अस्ति, तस्यैव च औषधत्वेन प्रयोगः इति विचारः साधुः। एतादृशं विवेचन एव विवेकः। एकमेव वस्तु, किञ्चित् अग्रे नयति वा? एकमेव वस्तु प्रयोगपरिवर्तनेन शुभाशुभं वा भवितुम् अर्हति। तयोः मध्ये विवेचनम् अस्ति विवेकः। विवेकेन एव मनः एकस्मिन् वस्तुनि सद्भवता अथवा दुष्टता अथवा तस्य उपयोगिता निर्धारयितुं शक्यते। अतः वैराग्यस्य अनुसरणं कर्तुं विवेकः आवश्यकः। मुक्तिं प्राप्तुं वैराग्यस्य महत् योगदानं वर्तते। एवं वैराग्यविवेकौ एव सत्कर्मणि अथवा विद्यामाया अस्ति। अग्रे यत् अस्माभिः चिन्तितमस्ति, कथम् अग्रगतिः भवेत्, वैराग्यः इति कथं जायते। वैराग्यः इत्युक्ते यद् वयं चर्चितवन्तः, तत्र कर्मस्य त्यागः न कर्मफलस्य एव। अतः इदानीं यत्किमपि तेन भावं कथं जायते, तत्र विवेकस्य उपयोगं करणीयं। यदा शुभं यत् कार्यम् उचितं वा अनुचितं वा तत् किञ्चित् चिन्तयित्वा एव तस्य तद् निर्धारयित्वा अग्रे गन्तव्यम्। यदा अस्माभिः विवेकस्य प्रयोगं कर्तुं शक्यते, तत्र तत् सत्कर्मणि इति ज्ञायते, तदेव विद्यामाया अस्ति। विवेकस्य उचितप्रयोगेन एव वैराग्यस्य उत्पत्तिः भवति इति चिन्तनमस्ति। सम्यक् सम्यक् इति अत्र विद्यामायाः साहाय्यं सर्वदा अपेक्षितम्। अत्र विवेकः वैराग्यम् इति सर्वदा स्मर्तव्यं। तत्र अस्माकं जीवनेषु तादृशपरिस्थितिः सर्वदा आयाति, तदानीम् अस्माभिः अपि विवेकस्य प्रयोगः करणीयः। एतादृशवस्तुनः उचितः प्रयोगः कः, अनुचितः प्रयोगः कः इति प्रथमतया निर्धारितव्यं। तदनन्तरं तदनुगुणं तत्र तादृशविषयस्य वस्तुनः प्रयोगः करणीयः। अपि च अस्माकं मनः तु तस्मिन् विषये न भवेत्, अस्माकं मनः तु परमात्मनि लीनं भवेत्।
वस्तुनः उचितः उपयोगः कः इति ज्ञातव्यः, तादृश उपयोगः करणीयः। मनः तु सर्वदा परमात्मनि भवेत्। अस्तु भगिनि, अग्रे अपि पठतु। दुष्कर्मणि अथवा अविद्यामाया विद्यामायायाः विपरीतं कर्मणि यानि चैतन्यस्य प्रतिबिम्बं मन्दं कुर्वन्ति अपि च प्रकृतेः नियमविरुद्धं गन्तुं नयन्ति तानि दुष्कर्माणि सन्ति। जीवात्मनः विकासः इत्युक्तौ केवलं चैतन्यस्य प्रतिबिम्बं स्पष्टतरम् अपि च घनत्वेन अधिकं भवति, यतोहि मनः सूक्ष्मतरं भवति। एतद् तदा एव सम्भवति यदा सूक्ष्मतां प्रति गतिवेगः वर्धते। यदि सूक्ष्मतां प्रति गतिवेगः वर्धते तर्हि एव मनः सूक्ष्मतरं भवितुम् अर्हति। मनः यदा अधिकं स्थूलेषु विषयेषु लीनं भवति तदा जीवात्मनः अधोगतिः भवति, यतः प्रकृतेः अधिकतया अभिव्यक्तया चैतन्यस्य प्रतिबिम्बं मन्दं भवति। स्थूलतायां मनः संलग्नं चेत् प्रकृतेः प्रभावे अधिकं तिष्ठति। अस्य परिणामः भवति यत् जीवात्मनः अग्रगतिः स्थगिता भवति। यानि कर्माणि प्रकृतेः नियमविरुद्धं कर्तुं नयन्ति तानि सूक्ष्मतां प्रति विकासस्य गतिम् अपि स्थगयन्ति। किमर्थं चेत् प्रकृतेः दूषणस्य दण्डस्य परिणामः अग्रगतेः प्राक् अनुभोक्तव्यः। जीवात्मा च तत्कालं यावत् सूक्ष्मतां प्राप्तुं निरुद्धः भवति। तत्र केन कर्मणि किं जायते अत्र दत्तमस्ति। अविद्यामाया इत्युक्ते किम्? अविद्यामाया इत्युक्ते यद् दुष्कर्माणि कुर्मः वयम् उचितम् अनुचितं तद् न चिन्तयित्वा यत्किमपि अस्माकं सुखं जनयति तादृशं कार्यं कुर्मः चेत् तद् दुष्कर्मणि भवति। कर्मणि तत्र अस्माकं मनुष्यस्य धर्मः अस्ति चैतन्यस्य प्रतिबिम्बं स्पष्टतया भवति मनुष्येषु, परन्तु एतादृशदुष्कर्मणि कुर्वन्ति चेत् तद् मन्दं भवति। तदपि अस्माकं गतिः सूक्ष्मतां प्रति यद् गतिः अस्ति तदपि स्थगयित्वा अस्माकम् अधोगतिः करोति, अधोगतिं प्रति अस्माकं नयति। अतः यदा वयं उचितकर्मणि कुर्मः तत्र सूक्ष्मतां प्रति अस्माकं गतिवेगः वर्धते, परन्तु विपरीतं भवति यदा दुष्कर्मं कुर्मः तत्र अधोगतिः न भवति। अधोगतिः प्रकृतेः दण्डनं रूपेण अस्माकम् अधोगतिः स्थगयित्वा अस्माकम् ऊर्ध्वगतिः स्थगयित्वा अधोगतिं कारयति प्रकृतिः। अतः तत्र चैतन्यस्य अपि प्रतिबिम्बं मन्दं भवति, तत्र सूक्ष्मतां प्रति अस्माकं गमनं न भवति, स्थूलमेव भवति, मनस्य स्थूलीकरणमेव भवति। सम्यक् भगिनि, सम्यक्, समीचीनं। सम्यक् सम्यक् सम्यक्। इत्युक्ते प्रकृतिः किम् इच्छति इति चेत् अस्माकं मनः सूक्ष्मं भवतु इति एव सा इच्छति। तर्हि अस्माकं व्यवहारः प्रकृतिनियमानुगुणं यदा भवति तदानीम् अस्माकं मनः अपि मनसः अग्रगतिं प्राप्तुं वातावरणं सम्यक् भवति। तदानीं वयं साधनामपि कुर्मः चेत् तदानीं मनः सूक्ष्मं भवति, अग्रगतिः सुलभेन भवति। परन्तु प्रकृतेः नियमानां विरुद्धे वयं गच्छामः, परन्तु साधनां कर्तुं वयं प्रयत्नं कुर्मः, तदानीं वातावरणं सम्यक् नास्ति चेत् साधनायाः करणेन अपि अग्रगतिः प्रायेण न भवेत्। साधनायामपि अस्माकं मनः विलीनं न भवति, लग्नं न भवति, यतोहि वातावरणं सम्यक् नास्ति। मनसः अग्रगतिं प्राप्तुं वातावरणं सम्यक् नास्ति चेत् साधनायाम् अग्रगतिः न भवति। अतः द्वयमपि तत्र एकः पक्षिणः किं विङ्ग्स् आफ् द सेम्, टु विङ्ग्स् आफ् द सेम् बर्ड् इति वदामः खलु, तथा अस्ति। अतः साधनायाम् अग्रगतिं प्राप्तव्यं चेत् तदानीं प्रकृतेः नियमानां विरुद्धे अस्माकं गमनं न भवेत्। तर्हि द्वयमपि अस्ति चेदेव अग्रगतिः भवति। तदर्थम् उत्तमकर्माणि अपेक्षितानि। तादृशकर्माणि इत्युक्ते विद्यामायायाः साहाय्यम्। अविद्यामायायाः साहाय्यं स्वीकुर्मः चेत् किं भवति इति चेत् साधनमपि न कुर्मः, प्रकृतेः नियमानामपि पालनं न कुर्मः,
तर्हि तत्र अविद्यामायायाः सहायम् अविद्यामायायाः सहायेन मनः सूक्ष्मं न भवति, स्थूलं भवति चेत् तत्र अग्रगतिः न भवति, कर्मफलानि बहूनि भवन्ति, तर्हि कर्मफलचक्रे वयं पतामः। अस्तु, तर्हि अस्तु, अहं चिन्तयामि अत्रैव स्थगनं कुर्मः अद्य। इतः अग्रिमसप्ताहात् वयं स्वीकुर्मः। इदानीमपि पुनस्मरणमेव जायमानम् अस्ति, तर्हि प्रायः अग्रिमसप्ताहे वयं समापयिष्यामः। अत्र कोऽपि किमपि वक्तव्यं वा? अस्तु, तर्हि अत्र स्थगनं कुर्मः, इदानीं विरमामः। धन्यवादः, नमस्कारः। नमस्कारः, धन्यवादः, हरि ओम् महोदय, धन्यवादः। धन्यवादः, नमस्कारः।